आलोक्यशैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोगा विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदिदो निर्गदिदो निजाय वर्गाय तादेन तव प्रभाव पूर्वादिगस्त्वय्यनुराग येषाम् ऐदिष्टतावत् बहुमानभार सुरादिराज सुराधिराजः सखदिव्यगव्या कुबेत्यतुष्टाव स नष्टगर्व स्पृष्ट्वा पदाब्जं मणिमौलिनादे स्नेहस्नुतैस्त्वां സുരഭിപ്പയോർഗോവിന്ദിതമഭ്യഞ്ചത് ഐരാവതോ വാദ ദിവ്യ ഗംഗ പാദോഭിരിന്ദ്രോ ജാതഹർഷ ജഗത്രയേശേ ത്യി ഗോകുലേശേ തധാഭിഷിക്ത സദി ഗോപവാട നമുക്ക് വൈകുണ്ഡപ്യലഭ്യം ശ്രി പ്രഭേദ अवदप्रभावाद् कदाचिदन्दर्यमुनं प्रभादे स्नायन् पिदा वारुणपुरुषेण नीतस्तमानेतुमगापुरीं त्वं तां वारुणीं कारणमर्त्यरूप सम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतादम् उभागतल्क्षणमात्मगेहम् पिधावदत्तच्चरिदं निजेभ्य हरिं विनिश्चित्य भवन्दमेदान् भवत्पदा लोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तल् दुरावमन्यैस्त्वमतीदृशस्तान् स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना घलु गोभसङ्गास्त्वयैव भूमन् पुनरुद्धृदास्ते करबदरवदेवं देवकुत्रावतारे परपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुभरूपि त्वं हि साक्षात्परात्मा पवनपुरनिवासिन् पाहि माम् आमयेभ्य സർവത്ര ഗോവിന്ദ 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 നാമ നാരായണ ോവിന്ദനസങ്കീർത്തോവിന്ദഗുരോ നമസ്തേ ഹരേ ശരണം ശരണം